जपाकुसुम संकाशं काशपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं जपाकुसुम संकाश काशपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं जपाकुसुम संकाशं काशपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं जपाकुसुम संकाश काशपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् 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 जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोहि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्
जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महादतिं दमौलि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्
जपाकुसुम संकाशं काश्यपेयं महारथिं तमोरि सर्वपापघ्नप्रणतोऽस्मि दिवाकरम् जपाकुसुम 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 काश्यपेयं महारथिं तमोरि सर्वपापघ्नप्रणतोऽस्मि दिवाकरम्